पूर्वषट्कद्वय उक्त अर्थयोः संग्रह एव अत्र इदानीं क्रियते। अस्मिन् नाम उत्तरषट्केषु नाम अन्तिमषट्केषु षट्के तत्र कथमित्युक्ते प्रथमषट्के तावत् त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन इत्यादिना षष्ठाध्याय समाप्तिपर्यन्तं तत्र ज्ञानसाधनानि निरूपितानि वर्तन्ते। ज्ञानस्य साधनानि अनन्तरं प्रथमषट्केऽपि द्वितीयाध्याये न त्वेवाहं न तुजासं न त्वं नेमे जनाधिपाः इत्यादिना तत्र जीवस्य नित्यत्वम् उक्तम्। एवं द्वितीयषट्के तु इदानीम् अस्माभिः निरूपणं कृतं। द्वितीयषट्के तु तत्र परमात्मनः महिमा भगवन्महिमा निरूपिता। अनन्तरं तत्र मध्ये सप्तमाध्याये भूमिरापो नलो इत्यादिना तावत् मध्ये किञ्चित् किञ्चित् तत्र तत्र विकीर्णत्वेन क्षेत्रशब्देन यानि उच्यन्ते भगवदावासस्थानानि तानि अपि तत्र उक्तानि वर्तन्ते। तस्यैव इदानीं संक्षेपेण कथय इति अयं पृच्छति। अतः अत्र इदानीं वस्तुतः क्षेत्रज्ञयोः अर्थः वक्तव्यः अस्ति। इदानीं क्षेत्रज्ञविषये एव क्षेत्रज्ञः कः क्षेत्रः कः कृष्णेन उक्तः क्षेत्रशब्दः किं नाम कमर्थं वक्ति इत्यत्र आवयोः नाम त्रयाणामपि किञ्चित् किञ्चित् वैलक्षण्यं दृश्यते। एतद् भाष्यरीत्या मध्वभाष्यरीत्या तु क्षेत्रशब्दवाच्यः कः क्षेत्रज्ञशब्दवाच्यः कः अनन्तरम् अर्जुनः कस्मिन् कस्मिन् विषये पृच्छति इति सः तदेव यद्यपि ज्ञानसाधनं जीवस्वरूपं भगवतः महिमा एवं क्षेत्रं चत्वारः पदार्थाः पूर्वम् उक्ताः। तस्यैव इदानीं बुद्धौ तस्य संग्रहः अपेक्षते। अन्यथा पुनः इदं भवति इति कृत्वा पुनः पृच्छति। संक्षेपेण पुनः तद्विषये कथयतु। यत् पूर्वम् उक्तं तस्यैव संग्रहेण कथयतु किञ्चित् संक्षेपेण कथयतु इति पुनः धारणार्थं बुद्ध्यारोहार्थं संक्षिप्य अस्मिन् अध्याये प्रश्नपूर्वकं तत् इदानीं प्रदर्श्यते। अत्र प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च ज्ञानम् एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं मिलित्वा षट्। प्रकृतिं पुरुषं क्षेत्रं क्षेत्रज्ञं ज्ञानं ज्ञेयम्। अत्र ज्ञानमित्युक्ते ज्ञानसाधनम् इत्यर्थः। यतः अन्यथा उत्तरत्र ज्ञानस्य निरूपणवेलायां ज्ञानसाधनान्येव निरूपितानि। पूर्वोत्तरयोः प्रश्नोत्तरयोः समानाधिकरण्यं न स्यात् इति कृत्वा ज्ञानम् इत्यस्य ज्ञानसाधनम् इत्यर्थः। पुरुषम् इत्युक्ते अत्र जीवः जीवमित्यर्थः। यतोहि क्षेत्रज्ञमिति शब्देन तु जीवः न अत्र क्षेत्रज्ञशब्देन तु परमात्मा उच्यते। एवञ्च यद् वैलक्षण्यमस्ति किमर्थं तथा उच्यते इति तु विचारं कुर्मः अग्रे तत् भवति। तदा एवं तत्र प्रथमप्रश्नस्य उत्तरं क्षिं क्षेत्रं किं क्षेत्रशब्देन किम् उच्यते इति प्रथमप्रश्नस्य समाधानम् ईश्वरेण परमात्मना उच्यते। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते इति। अत्र वस्तुतः किं प्रष्टव्यमासीत् अनेन यतोहि मोक्षं प्रति हेतुर्भवति परमात्मनः ज्ञानं। क्षेत्रज्ञानेन किं प्रयोजनं क्षेत्रज्ञस्य ज्ञानं खलु अपेक्षते। अतः किमर्थमत्र उच्यते इत्युक्ते क्षेत्रज्ञस्य ज्ञानार्थं क्षेत्रज्ञानम् अपेक्षते खलु। क्षेत्रं जानाति इति क्षेत्रज्ञः सः क्षेत्रस्य ज्ञानम् अपेक्षते। अतः क्षेत्रस्य ज्ञानं पूर्वम् अपेक्षते तदुत्तरं क्षेत्रज्ञस्य ज्ञानं। यद्यपि क्षेत्रज्ञज्ञानमेव मोक्षं प्रति हेतुः परन्तु क्षेत्रज्ञानम् अपेक्षते। इदं शरीरं कौन्तेय इति शरीरशब्द इदं शरीरं नाम दृश्यमानं पुरोवृत्ति दृश्यमानं शरीरम् इदम् इति अर्थो न तदपि अयमपि अर्थः। किमर्थम् इति किञ्चित् विचारः कर्तव्यः अस्ति। सोपि नाम
उपसंहारे तत्र उच्यते तत् नाम अत्रैव समाधानं लभ्यते नाम अव्यक्तं महत्तत्वम् अहङ्कारतत्वं यद्यत् भगवतः आवासस्थानम् अस्ति तत्सर्वं शरीरशब्देन इदं शरीरम् इति सर्वं सूक्ष्मं स्थूलं च सर्वम् अतः शरीरशब्देन कथं वर्ण्यते तत् शरीरशब्देन सर्वम् अव्यक्तादितत्त्वं तत्त्वम् अहङ्कारतत्त्वं महत्तत्त्वम् एतत् सर्वं शरीरशब्देन कथम् अभिलप्यते शृ हिंसागत्योः इति धातुः शर्च ईरञ्च शरीरम् इति कर्मधारय समासः शर्च इत्युक्ते श्रीहिंसागत्योः इति धातुः तत्र नाम क्षीनिवासगत्योः क्षीयते स्थीयते इत्यर्थः यत्र परमात्मना स्थीयते तत् शर् तत् शर् परमात्मना कुत्र स्थीयते सर्वत्र स्थीयते अव्यक्तादि तत्त्वेषु सर्वत्र स्थीयते इति कृत्वा सर्वाणि तत्त्वानि 25 तत्त्वानि सर्वाणि अपि शर् भवति एवञ्च अनन्तरं किमस्ति शर् ईरञ्च ईरशब्दस्य तावत् प्रेर्यते ईरप्रेरणे इति धातुः तेनैव तत्र प्रविश्य तं प्रेरयति प्रपञ्चं प्रेरयति अतः तत् सर्वं प्रेरयति एवञ्च प्रेरणामपि करोति इति कृत्वा शरीरशब्देन यत् प्रेर्यते अतः सर्वम् अव्यक्तादीनि तत्त्वानि उच्यन्ते अतः इदं शरीरं क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तं कः वेत्ति मम शरीरम् अहं जानामि तर्हि क्षेत्रज्ञमिति शब्देन एतैरुक्तरीत्या जीवः इत्यपि भवितुमर्हति खलु इति शङ्का स्यात् तस्यापि समाधानम् अग्रिमश्लोके एव दीयते अतः परन्तु क्षेत्रज्ञं यद्यपि एतश्लोकमात्रपरिशीलनेन तु क्षेत्रज्ञम् अहमपि भवामि परमात्मा तु भवत्येव परन्तु उत्तरश्लोकं यदि पश्यामः क्षेत्रज्ञञ्च चापि मां विद्धि सर्वक्षेत्रेषु भारत इति अस्ति एतस्मिन्नेव क्षेत्रे इति नास्ति सर्वक्षेत्रेषु यः अस्ति तमेव क्षेत्रज्ञं तादृशं मां विद्धि इति अस्ति तस्मात् अत्र क्षेत्रज्ञशब्देन पूर्वप्रकरणे यः प्राप्तः सकल गुणपरिपूर्णः सगुणः स एव अत्र अनुवर्तते इति एतेषां भाष्यरीत्या व्याख्यानं प्रचलति अतः क्षेत्रम् इति शब्देन तदुच्यते क्षेत्रज्ञशब्देन क्षेत्रज्ञञ्च चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर् यज्ञानं यत्तत् ज्ञानं मतं मम इति अत्र पूर्वम् एतद्यो वेत्ति इति एकवारम् उक्तं पूर्वम् एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तद्विदः इति पुनः क्षेत्रज्ञं चापि मां विद्धि इति पुनः कथयति यः तं वेत्ति सः क्षेत्रज्ञः इति उक्तं पुनः मां वेत्ति इति कुतः वक्तव्यं व्यर्थं खलु इति जिज्ञासा स्यात् तस्य अभिप्रायः एवं क्षेत्रज्ञं चापि मां विद्धि सर्व सत्यमिति अस्ति एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तद्विदः इत्येवमस्ति पाठः तथा पाठः एतेषां कृते क्षेत्रमित्यभिधीयते इति पाठः वा द्वितीयश्लोके तु क्षेत्रज्ञमिति एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तद्विदः इत्येव द्वितीयश्लोके तृतीयश्लोकेपि तदेव अस्ति क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत इति श्लोकद्वयेपि क्षेत्रज्ञशब्दः एव प्रयुक्तः अस्माकं पाठे अत्र इदानीं पूर्वं द्वितीयश्लोके क्षेत्रज्ञम् इति एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञमिति तं तद्विदः इति अनेन यः वेत्ति क्षेत्रं सः क्षेत्रज्ञः इति उक्तं सः कः वेत्ति सः क्षेत्रज्ञः पुनः मां विद्धि इति क्षेत्रज्ञं तं चापि मां विद्धि सर्वक्षेत्रेषु भारत इति कथनं कुतः व्यर्थं खलु इति जिज्ञासा भवेत् तत्र समाधानं जीवस्यापि किञ्चित् ज्ञानं तु भवत्येव अतः क्षेत्रज्ञशब्देन तमपि गृह्णीयात् इति प्रसङ्गः अस्ति
अतः तस्य व्यावृत्तिः इष्यते कृष्णेन सः क्षेत्रज्ञो न अहमेव क्षेत्रज्ञः इति नियमार्थं सः मां विद्धि इति पुनरेकवारम् उक्तवान् इति समाधानं भागवततात्पर्ये उक्तम्। अतः दार्ढ्येन वक्तव्यम् इति अस्य मनसि अस्ति इति कृत्वा तथा पुनरेकवारम् उक्तवान् इति। अनन्तरं यद्यपि क्षेत्रज्ञं चापि मां विद्धि इति अलं सर्वक्षेत्रेषु इति कुतः पुनः क्षेत्रज्ञं चापि क्षेत्रज्ञविषये प्रश्नः आसीत् अर्जुनस्य सम्यक् अन्यो न परमात्मा एव क्षेत्रज्ञः इति कथनम् अपेक्षते समीचीनं तावदेव अलं सर्वक्षेत्रेषु इति कुतः तत्र इदं शरीरं कदाचित् एकमेव न अव्यक्तादीनि यानि यानि क्षेत्राणि सन्ति सर्वाण्यपि क्षेत्रभूतान्येव इति इत्युक्ते क्षेत्रशब्देन कदाचित् अन्यः अर्थः न ग्राह्यः परमात्मनः आवासस्थानं यद्यद् भवति तत्सर्वं क्षेत्रपदेन उच्यते इति बोधनार्थं सर्वक्षेत्रेषु इति पुनरेकवारं तस्य उल्लेखः अनेन कृतः। अतः सर्वक्षेत्रेषु स्थितं मां क्षेत्रज्ञं विद्धि इति अव्यक्तादिषु क्षेत्रशब्दः अन्वर्थो भवति इति भाष्यकारैः निरूपितः। इतः परं पुनः तस्य जिज्ञासा विशेषजिज्ञासा सामान्यजिज्ञासा तु तेन जिज्ञासायां समाधानं लब्धम्। इतः परं विशेष तत्क्षेत्रं यच्च यादृक् यद्विकारी यतः यत् यः यत्प्रभावः तत्समासेन सप्तविधप्रश्नाः सन्ति अत्र। इत्युक्ते तत्र अत्र तत्क्षेत्रं यत् यच्च नाम यत् स्वरूपं किं स्वरूपम् अनन्तरं यादृक् इत्यस्य यत् प्रकारं यद्विकारी इत्यत्र यस्य विकारः यद्विकारः सः अस्य अस्ति इति यद्विकारी इति न किन्तु यश्चासो विकारश्च यद्विकारः यद्विकारोत्तरं मतुवर्तक इनि प्रत्ययः यद्विकारी यादृशविकारविशिष्टः इति क्षेत्रशब्दः। अनन्तरं यतः इति अस्ति। यतः नाम यस्मात् पुरुषात् नाम यादृश प्रवृत्त्यनुकूलधर्मयुक्तात् पुरुषात् भवति इदं प्रवृत्तिर्जायते इति। यत् इति अस्ति पुनः यत् शब्दस्य यस्मात् नाम इदं शत्रन्तरूपम् इणिगतो धातोः शत्रन्तं रूपं यत् इति इदं यत् इत्युक्ते यत् ये यानि इति न अत्र यत् इत्युक्ते यस्मात् गतिमत् प्रवर्तते इति इत्यर्थः। एवञ्च पुनः प्रवर्तकः कः यत् यः नाम यत् स्वरूपः यत् प्रभावः एवं यादृशसामर्थ्यविशिष्टवान् इति सप्तधा प्रश्नः। अयं प्रश्नः अत्यन्तं बल्बजः इति न मन्तव्यः। अयं प्रश्नः अत्यन्तम् उचितः एव यतः विश्वसनीयः सर्वैः इत्येतदर्थं प्रामाणिकमिदम् इति वक्तुं ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितम् इति तत्र प्रामाणिकत्वं द्योतयितुं किञ्चित् प्रश्नस्य इदं क्रियते। इत्युक्ते एतत् अयं प्रश्नः युक्तः एव ऋषिभिरपि अङ्गीकृतः एव इति अयं विचारः। तत्र इदानीं प्रथमप्रश्नस्य संक्षेपेण उत्तरं ददाति। प्रथमप्रश्नः क्षेत्रविषये प्रश्नः। क्षेत्रं तत्र क्षेत्रस्वरूपं किं तस्य विकारः कः इति यत् प्रतिज्ञातं खलु तत्र महाभूतानि अहङ्कारः बुद्धिः अव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्च च इन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं संघातः चेतना धृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्। अत्र पंचभूतानि महाभूतानि अहंकारशब्देन महत्तत्वमपि ग्राह्यं। बुद्धिः इत्युक्ते अंतःकरणस्यैव प्रभेदः सः। अव्यक्तं नाम सत्त्वरजतमो गुणात्मिका प्रकृतिः।
ಇಂದ್ರಿಯಾಣಿ ದಶೈಕಂಚ ಇತ್ಯುಕ್ತೆ ಪಂಚಕರ್ಮೇಂದ್ರಿಯಾಣಿ ಪಂಚಜ್ಞಾನೇಂದ್ರಿಯಾಣಿ ಮನಃ ಇತಿ ಏಕಾದಶ ಇದಮಪಿ ಇಂದ್ರಿಯಂ ಇಂದ್ರಿಯ ಗೋಚರಾः ಇತ್ಯುಕ್ತೆ ತತ್ರ ಶಬ್ದಸ್ಪರ್ಶरूपरसगन्धादि विषयाः एतत् क्षेत्रम् इति समासेन उक्तमत्र अत्र संघातो नाम यदि संघात चेतना धृतिः इति पदच्छेदः कृतः तत्र संघातः नाम शरीरं संघातः शब्दस्य शरीरमित्यर्थः चेतना शब्दस्य चेतसः व्याप्तिः चेतसः व्याप्तिः नाम चेतस नाम अत्र मनसः व्याप्तिः इत्यर्थः धृतिः धैर्यम् एतत् सर्वं न आत्मनः धर्मः एतत् सर्वं नाम अत्र उक्तं विकारभूताः प्रकृतेर्विकारभूताः उच्यन्ते अत्र आत्मनः नाम चेतना इत्युक्ते मनसः अन्तःकरणस्य व्याप्तिः इति अतः एव आत्मसम्बन्धो नास्ति इदानीं रामानुजीय भाष्यस्य चेतनाधृतिः एवम् आधृतिः इति एवम् एतत् सर्वं क्षेत्रमित्यभिधीयते तावन्मात्रं न इतोपि गीतातात्पर्ये इतोपि अधिकं किञ्चित् उक्तम् इदं तु अस्माकं स्थूलदृष्ट्या किञ्चित् दृश्यते एतत्तु भगवतः आवासस्थानं परन्तु तत्तदभिमानी देवताः सन्ति तत्र एकैकस्यापि तत्त्वस्य एकैक अभिमानी देवता वर्तते सोऽपि तदपि आवासस्थानमेव भवति इति कृत्वा सोऽपि अत्र ग्राह्यः इति प्रमाणपुरस्सरं तत्र प्रमाणम् अपि निरूपितम् एतदनन्तरं ज्ञानसाधनानि पृष्टानि वर्तन्ते ज्ञानसाधनं खलु पृष्टं क्षेत्रज्ञः एवं ज्ञानसाधनानि पृष्टानि वर्तन्ते ज्ञानसाधनानि तत्र यच्च यादृक्च यद्विकारी एतत् त्रितयम् उक्तं यच्च यादृक्च यद्विकारी इति एतत् त्रयं निरूपितम् इतः परं कस्मात् प्रवृत्तिः अस्य प्रवृत्तिरपेक्षते खलु तत्त्वानां प्रवृत्तिः कस्मात् तस्य सामर्थ्यं किं नाम ज्ञेयं यत्तत् प्रवक्ष्यामि इति 18मे श्लोके तत्र उच्यते परन्तु तादृशस्वरूपं बुद्धौ आरोहार्थं तत् साधारणश्रवणेन तादृशं तत्त्वं बुद्धौ नैव आरोहति यत उत्तरत्र ज्ञेयस्वरूपं यद् वक्तव्यमस्ति तत् बुद्धौ नैव आरोहति अतः तादृश भगवतः ज्ञानार्थं साधनानि उच्यन्ते अमानित्वम् आत्मनः अमानित्वं नाम श्लाघनाराहित्यं नाम स्वस्य विषये स्वयमेव कथम् एतत् नैव नापेक्ष नाम साधकस्य भगवतः महिमायाः बुद्धौ आरोहार्थम् इदं विरोधी भवति अनन्तरं दम्भशब्देन आत्मनः अल्पत्वं ज्ञात्वापि महत्त्वं प्रदर्श्यते अयं दम्भः इत्युच्यते तद्राहित्वमेव अदम्भित्वम् इति अनन्तरं क्षान्तिः शब्देन सहिष्णुत्वम् आर्जवं नाम सन्मार्गे मनोवाक्कायकर्मणाम् अवैपरीत्यं तत्र वैपरीत्यं नाम वचस्येकं मनस्येकं कर्मण्येकं दुरात्मनाम् इति किञ्चिदस्ति किञ्चिदस्ति अन्यदन्यत् इति तद् ऐक्यं स्यात् इदमेव आर्जवम् इत्युच्यते एव च जन्ममृत्युजराव्याधि दुःखदोषानुदर्शनम् एतदपि अत्र इत्युक्ते पुनरागच्छति तन्मध्ये असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु तत्र पुत्रदारगृहादिषु असक्तिः नाम स्नेहाभावः अनभिष्वङ्गः नाम अतिपक्वस्नेहाभावः इत्यादिकम् अपेक्षते अनन्तरं मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि इति
अत्र भाष्यकारे किञ्चित् लिखितमस्ति मयि च अनन्ययोगेन भक्तिः अव्यभिचारिणी पूर्वं यथा उक्तं मयि अनन्ययोगेन भक्तिः अव्यभिचारिणी भक्तिश्च अपेक्षते अनन्ययोगेन भक्तिः नाम रमा ब्रह्मादि स्वातन्त्र्य असम्बन्धेन तदविषयिणी इत्यर्थः पूर्वम् अनन्यश्चासो योगश्च अनन्ययोगः तेन अनन्ययोगेन इति पूर्वं यथा पृष्टं तदेव अयमपि अत्रापि इत्युक्ते परिवारत्वेनैव तस्य उपासनं कर्तव्यम् एते सर्वे विष्णुपरिवारभूताः अन्ये सर्वेपि देवताः इति अव्यभिचारिणी भक्तिः अनन्तरं विविक्तदेशसेवित्वं नाम अरतिर्जनसंसदि जनसम्मर्दहीन शुद्धस्थानस्थितिः अस्माकम् अपेक्षते इति अत्र पश्यन्तु इदानीम् इतः परम् एकम् इदम् आगच्छति अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा इति अत्र अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा इति अस्ति ज्ञानसाधनानि उक्त्वा एतत् ज्ञानमिति प्रोक्तम् इति कृष्णेन उच्यते ज्ञानशब्दस्य यद्यपि तत्त्वज्ञानार्थदर्शनम् इत्यनेन तावत् तत्र तत्त्वज्ञानार्थदर्शनम् इत्यस्य कः अभिप्रायः वक्तव्यः नाम भाष्ये तु ज्ञानम् इत्यस्य ज्ञानसाधनम् इति अर्थः कृतः परन्तु तात्पर्ये तु तत्त्वज्ञानार्थदर्शनम् इत्यस्य अपरोक्षज्ञानम् इति अर्थः गृहीतः दर्शनम् एवं दर्शनशब्दस्य अपरोक्षज्ञानम् अपरोक्षज्ञानं तत्त्वज्ञानार्थविषये तत्त्व नाम एवं तत्र किम् इत्युक्ते तत्त्वज्ञानार्थसाधनमिति शब्दस्य अपरोक्षज्ञानं कथम् इति तत्त्वज्ञान रूप तत्त्वज्ञान एवं परोक्षज्ञानार्थविषये सत्यं तथा आलोचितमस्ति इदानीम् आलोचनीयं तत्त्वज्ञानार्थविषयकं नाम परोक्षज्ञानं तत्साधनम् अपरोक्षज्ञानम् इति ग्रहीतुं शक्यते परन्तु इदानीम् अयं क्लेशो नास्ति इत्युक्ते पूर्वोक्तेषु 20 ज्ञानसाधनेषु इदं न भवति अतः अन्तिमं यत् ज्ञानमपि भवति अन्तिमं तत्त्वज्ञानार्थदर्शनमिति अपरोक्षज्ञानमिति यदि अङ्गीक्रियते चेत् तर्हि ज्ञानं साधनेषु एकं ज्ञानमपि उक्तं साधना पेटिकायाम् एकं ज्ञानम् अन्यानि सर्वाणि ज्ञानसाधनानि उक्तानि सन्ति तस्य कथं परिहारः इत्युक्ते तत्त्वज्ञानार्थदर्शनमित्यस्य अपरोक्षज्ञानं तस्य साधनं भवति शास्त्रार्थपर्यालोचनम् अर्थद्वयं तत्त्वज्ञानार्थदर्शनमिति शब्दस्य अर्थद्वयमिति अङ्गीक्रियते चेत् एवञ्च ज्ञानशब्दः ज्ञानसाधनपरः अपि भवति ज्ञानपरः अपि भवति इदानीम् एतज्ज्ञानमिति प्रोक्तमित्यत्र एतत् शब्देन अन्तिमम् अपरोक्षज्ञानमपि गृहीत्वा तत्त्वज्ञानार्थदर्शनं रूपं यज्ञानम् इति भवितुमर्हति अनन्तरं ज्ञानसाधनमिति गृह्यते चेत् सोऽपि अर्थः नाम परोक्ष शास्त्रार्थपर्यालोचनं ज्ञानसाधनं भवति अपरोक्षज्ञानं तु साक्षात् ज्ञानमेव भवति अतः ज्ञानमिति शब्दस्य करणार्थेपि भवितुमर्हति भावार्थेपि भवितुमर्हति इति कृत्वा एतज्ज्ञानमिति शब्दस्य यदि करणमर्थः गृह्यते तर्हि तदानीं शास्त्रार्थपर्यालोचनमिति अर्थः ग्राह्यः यदि ज्ञानशब्दः भावार्थकः यदि स्यात् तर्हि तत्त्वज्ञानार्थदर्शनं नाम अपरोक्षज्ञानम् इति ग्राह्यम् एवञ्च इदम् उपपादयितुं शक्यते इति तात्पर्ये इदम् उक्तम् इतः परं ज्ञेयस्वरूपं किम् इति जिज्ञासा तस्य समाधानं तु ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते अत्र यदि अनादिमत्परं ब्रह्म इति जीवपरतया
किञ्चित् व्याख्यानं कृतम् अस्माकं तु पूर्वस्मात् प्रवृत्ति कृष्णः एव अत्र अनादिमत् परं ब्रह्म इत्युक्ते कृष्णः एव सस्यैव सदपि न सः न सत् सः न असत् सदसद्विलक्षणः इति वा भाति परन्तु कः अभिप्रायः तस्य इति किञ्चित् आलोचनीयम् अस्माभिः तत्र ज्ञेयस्वरूपं किम् इति पृष्टे तस्य ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्वा अमृतम् अश्नुते यस्य ज्ञाने सति अमृतं रूपं मोक्षः प्राप्नोति तदेव परब्रह्मशब्देन तत्र परं ब्रह्म भवति तदेव ज्ञेयं भवति इति तस्य स्वरूपं किम् इत्युक्ते अनादिमत् परं ब्रह्म न सत् न असत् इति एवं रीत्या तत्र अनादिमत् इत्युक्ते नाम जनिरपि नास्ति इत्येव खलु नाम जनिः नास्ति इति प्रतीयते तर्हि अनादित्येव कथनम् आलं खलु अनादिमत् इति मतु प्रत्ययः कुतः इति जिज्ञासा तु उदेति जनिः नास्ति इत्येव अर्थः स्यात् अत्र आदिमत् इत्युक्ते आदिमत् अर्थात् आदिमत् इत्युक्ते प्राकृतदेहादि रहितः इत्यर्थः आदिमद्देहवर्जितं तत् अनादिमत् इत्यभिप्रायः आदिमत् इदं शरीरं प्राकृतशरीरं तत् यस्य नास्ति न विद्यते सः अनादिमत् प्राकृत आदिमद्देहवर्जितम् अनादिमत् अन्यथा अनादि इत्येव स्यात् इति भाष्यकारैः उक्तं कृत्यमस्ति इति तथा शब्दप्रयोगे किञ्चित् कृत्यमस्ति अनन्तरं तत्र न सत्तन्नासदुच्यते इति अस्ति परमात्मा अपि क्षेत्रान्तर्गतो भवति खलु क्षेत्रान्तर्गतोपि सोऽपि भवति स्वस्मिन् स्वः अस्ति नाम परमात्मनि सोऽपि वर्तते तत्र पूर्वं क्षेत्रान्तर्गतो भूत्वा सः क्षेत्रज्ञः इत्युच्यते किमर्थं तथा इति पृष्टे तद् ब्रह्म सच्छब्देन सत् इत्युक्ते व्यक्तम् इत्यर्थः असत् इत्युक्ते अव्यक्तम् इत्यर्थः एवञ्च कार्यं कारणं व्यक्तं न भवति कार्यं तु व्यक्तं भवति एवञ्च कार्यकारणात् अपेक्षया सः विलक्षणः इत्यर्थः अथवा मूर्तं सदिति सम्प्रोक्तम् अमूर्तम् असदिच्यते असदुच्यते इति स्मृत्या सः मूर्तामूर्तविलक्षणः व्यक्ताव्यक्तविलक्षणः इत्येव अर्थः न तु सः सदैव नाम वस्तुतः सत् न भवति अथवा असत् न भवति इति सदसद्विलक्षणः इति यः अर्थः तथा अर्थो न मूर्तामूर्तविलक्षणः अथवा व्यक्ताव्यक्तविलक्षणः कार्यकारणापेक्षया सः विलक्षणः इति अनन्तरं सः सर्वत्र इतोपि एकं स्वरूपं तत्र उच्यते तस्य प्रभावः उच्यते परमात्मनः प्रभावः किमित्युक्ते सर्वतः पाणिपादं तत्सर्वतोक्षि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति इति परब्रह्मणः सामर्थ्यं कथं जगतः अपि वैलक्षण्यम् अपेक्षते खलु अस्माकं तु चक्षुषा द्रष्टुं शक्यते पादेन गन्तुं शक्यते सर्वेण सर्वं कर्तुं नैव शक्यते परमात्मनः तथा नास्ति सर्वतः सः सर्वं करोति इति अतः तादृशं सामर्थ्यं सर्वतः नेह नास्ति किञ्चन इति इह किञ्चन तत्र भेदः नास्ति तस्य सर्वं सर्वात्मकम् इत्येव तस्मिन् विषये परमात्मनः विषये सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति इति परमात्मनः एवं बहुधा वेदान्ते उक्ताः ये प्रमेयाः स्वरूपं यत् स्वरूपं तत् प्रभावः सर्वोपि उक्तः परन्तु अत्र परमात्मनः महिमाकथनवेलायां तत्र इदं सर्वम् अपेक्षते यतः अर्हता अपेक्षते परमात्मनः ज्ञानार्थम् अर्हता अपेक्षते किमर्थं प्रपञ्चस्य तात्विकं विवेचनम् अपेक्षते वा गीताध्ययनवेलायां प्रपञ्चस्य तात्विकाध्ययनं मध्ये कुतः व्यर्थं खलु इति शङ्का तत्र उच्यते इदानीं अत एव अस्माकं नाम भाष्यकारैः
तत्र निरूपितं नाम पञ्चवेदानां कथनम् अपेक्षते एव, अन्यथा तु ईश्वरे महिमातिशयः नैव स्यात्। अतः परमात्मनः स्थितिः कीदृशी वर्तते, एतत्तु नाम इदं तत्त्वं केन प्रेरितमस्ति, तत्त्वानि कतिविधानि वर्तन्ते, सः कुत्र कुत्र अस्ति इति सूक्ष्मज्ञानम् अपेक्षते। तद्विना यथा रोगस्य ज्ञानं नास्ति, रोगिणः स्वरूपं न ज्ञायते, औषधस्य ज्ञानं नास्ति, तर्हि वैद्येन औषधं दातुं नैव शक्यते। अतः सर्वं ज्ञानमस्ति चेदेव तस्य नाम अस्माकं संसारस्य वेदनायाः परिहारः, संसारस्य प्रथमतः ज्ञानमपेक्षते। कुत्र वेदना अस्ति, वेदनायाः मूलं किं, संसारस्य बीजं किम्, एतदर्थं संसारस्य ज्ञानं नाम तत्त्वानां ज्ञानं। संसारस्य ज्ञानम् इत्युक्ते अस्माकम् इदं किं किं तत्त्वं, कुतः एवं भवति, तत्र प्रेरकः कः, अस्माभिः कुत्र गन्तव्यः, इतः परं विमोचनार्थं किं कर्तव्यम् इत्येतत् ज्ञानार्थम् अस्य निरूपणम् अत्र सङ्गतम् अस्ति इत्युक्त्वा विरम्यते। हरे नमः। குணத்திரய விபாக யோகம் அப்படின்ட்டு 14வது அத்தியாயம் 3 குணங்களை இங்கே பிரித்து சொல்கிறார். இது மேலே திருப்பி 16, 17 அத்தியாயங்களில் இதை பற்றி விஸ்தாரமாக வரப்போகுது. ஆனால் அந்த 3 குணங்கள் என்ன, அங்கங்கே நம்ம கேட்கக்கூடியதான சத்வரஜதமோ குணங்களை பற்றி இங்கே ஒரு அறிமுகம் சொல்கிறார்.